विषयेष्वन पायिनी त्वामनुस्मरतः सामे हृदयान्मापसमर्पतु। नमस्कारः सर्वेभ्यः। अद्य अस्माकं जीवनस्य एषः पावनः क्षणः यत् उत्तरप्रदेशसंस्कृतसंस्थानं लखनऊ द्वारा गृहे गृहे संस्कृतम् इत्यस्य योजनान्तर्गतं सामूहिकं समुद्घाटनं विधीयते। अस्याः योजनायाः अथवा अस्य सत्रस्य मुख्य विषयः अस्ति कृपया सर्वे हरि ओम। कृपया स्वस्य माइक कृपया सर्वे म्यूट एव स्थापयन्तु इति निवेदनम्। अस्तु, तो अस्य सत्रस्य मुख्यः विषयः अस्ति संस्कृतेन बौद्धिक विकासः। भाषायाः महत्त्वं तु जगति सर्वत्रैव दृश्यते, किन्तु संस्कृतभाषायाः विशेषः एव महत्त्वः। एषा भाषा केवलं संवादस्य साधनं न, अपि तु भारतीयविद्यानां तत्त्वज्ञानस्य, नीतिशास्त्रस्य, आयुर्वेदस्य, गणितस्य च मूलं परमं च स्रोत्रम् अस्ति। अस्तु, यदा वयं कस्यचिदपि कार्यक्रमस्य प्रारम्भं कुर्मः तदा सर्वप्रथमं वयं मङ्गलम् आचरामः। अतः वैदिकमङ्गलाचरणं कर्तुम् इतोपि मङ्गलम् आचरयितुम् अहं मुकेश कुमार पाठक महोदयं निवेदयामि। हरि ओम। नमो नमः। ओम गणानान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिं हवामहे वसो ममयाहमजानि गर्वधामा त्वमजासि गर्वधाम्ना। ॐ अम्बे अम्बिके बालिके नमः नायति कश्चन सा काम्बीलवासिनीं माम्। ॐ स्वस्ति न इंद्रो वर्धसरवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता। ॐ द्यौः शान्तिरन्तर्गचगुङ् शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुङ् शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। धन्यवादः। नमो धन्यवादः महोदय। धन्यवादः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। मातुः सरस्वत्याः कृपाप्रसादं प्राप्तुं सरस्वती वन्दनां च कर्तुम् अहं खुशी शर्मा महोदयाम् आकारयामि।
सर्वेभ्यो नमो नमः। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणामृदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्मसंस्कार देवै सदा वन्दिता सरस्वती भगवती निशेषजाड्यापः शुक्लां ब्रह्मविचारसार परमा आद्यां जगत्व्यापिनी वीणा पुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधती पद्मासने संश्रितां वन्दे तां परमेश्वरी भगवती बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां। धन्यवादः महोदये। संस्थानमेतत् जयतु भुवि उत्तरप्रदेशजमद्भुतम्। संस्थानस्य शोभां वर्धयन्ति संस्थानगीतिकां गातुम् अहं सोनूदेवी महोदयाम् आकारयामि। नमो नमः। श्रुतिसारभारविचारहारं ग्राहयात् प्रतिपलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयात् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं वसुधाधिकाभिकमनीयर्जुन सारकं मन्दिरं भवभूतिपञ्चमवेद भारति भावभावनचन्दिरं कवि कालिदास कलाकलापं दर्शय कवि संश्रितं संस्थानमेतज्जयतु भुवि जमद्भुतं प्राकविहा भाषा प्रसारण संस्थानों में पुरोहितादि सुरात्र वैभवरक्षकं निद्रा
गुण शोधकम संतानुमेता जयतु भुवि उत्तर प्रदेश जमादो यः कोऽपि यत्र स्वप्रस्तुतिं ददाति सः कृपया स्वस्य चलचित्रमपि उद्घाट्य एव वदेत्। तु हे देव तव नमः सर्वेभ्यः। नम ध्वनि आयाति? अधुना स्वागतम् आयत्। आं महोदय। ध्वनि अस्तु। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। गुरो गिरिवाणे भाषायाः त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतमेतत् इयं मङ्गलमयी वेला, दिनं नो धन्यतमेतत् इयं मङ्गलमयी वेला। वयं यदि बालिकायेते त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। न काचित् भावना भक्तिः, न काचित् साधना शक्तिः, न काचित् भावना भक्तिः, न काचित् साधना शक्तिः। परं श्रद्धा सुमञ्जलिभिः त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेकं, किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेकं। न बाला विस्मृतिं नेयाः त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। गुरो गिरिवाणे भाषायाः त्वदीयं स्वागतं कुर्मः, त्वदीयं स्वागतं कुर्मः। धन्यवादः। नमः सर्वेभ्यः। धन्यवादः भगिनी। सम्प्रति प्रास्ताविकं वक्तुं गृहे गृहे संस्कृतम् इति योजलगौतम महोदयं निवेदयामि। अनिल महोदय।
सर्वेभ्यो नमो नमः। ध्वनि आयाति मम? हाँ महोदय। अस्तु अस्तु अस्तु। वंदे संस्कृत मातरम। प्रप्रथमो वाग्देवीं सरस्वतीं नत्वा अद्य उत्तर प्रदेश संस्कृत संस्थानेन संचालिता गृहे गृहे संस्कृतं योजनायाः अस्य सत्रस्य तृतीयचक्रस्य उद्घाटनं वर्तते। अस्मिन् सत्रे उत्तर प्रदेशस्य विभिन्नेषु जनपदेषु प्रायशः 54 केन्द्रेषु संस्कृत भाषा शिक्षण कक्षाणां संचालनं भविष्यति। तो यथा भवन्तः जानन्ति एव प्रतिमासे उद्घाटनं समापनं भवति एव। तस्मिन्नेव क्रमे उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्याः श्रीमन्तः विनय श्रीवास्तव महाभागाः ये परोक्षरूपेण अत्र समुपस्थिताः सन्ति। निदेशक महोदयेन प्रकल्पिता एषा योजना महोदयानाम् आशीर्वादेन प्रतिपदं प्रतिक्षणम् अग्रे सरति। अतः निदेशकवर्येभ्यः स्वपक्षतः अथ च प्रशिक्षकाणां समन्वयकानां पक्षतः अहं स्वागतम् अभिनन्दनं वन्दनं च अभिविनज्मि। ततः परम् अत्र सत्रे अस्मिन् विराजमानाः सन्ति उत्तर प्रदेश संस्कृत संस्थस्य वरिष्ठ प्रशासनिक अधिकारिणः श्रीमन्तः दिनेश मिश्र महाभागाः। येषां महत् परिश्रमेण एषा योजना स्वस्य लक्ष्यं प्राप्नोति। मध्ये मध्ये महोदयाः स्वप्रेरणया अस्माकम् उत्साहवर्धनं कृत्वा स्ववचोभिः अस्मान् प्रकाशयन्ति अपि। अतः हृदयेन महोदयानां कृते स्वागतम् अभिनन्दनं च ज्ञापयामि। सत्रे अस्मिन् विराजमानाः अस्याः योजनायाः योजना प्रभारिणः श्रीमन्तः भगवान सिंह चौहान महाभागाः। येषां नेतृत्वे एषा योजना निर्बाधरूपेण गृहं गृहं प्रति सञ्चरति। महोदयेभ्यः मम पक्षतः स्वागतम् अभिनन्दनं च। ततः परं महाकुम्भेऽस्मिन् विराजन्ते परम विद्वांसः वाच्यार्थ लक्ष्यार्थ भाव विभाव स्वरूपम् इव विविधेषु क्षेत्रेषु विज्ञ विचक्षणाः प्रशासनिक अधिकारिणः श्रीमन्तः जगदानंद झा महोदयाः। एते महोदयाः संस्कृत भाषायाः प्रचाराय प्रसाराय च आभाषिक पटले देशे एव न अपितु विदेशेषु अपि अहर्निशं कार्यं सम्पादयन्ति। समये समये महोदयः स्वस्य स्वीयेन आशीर्वादेन योजनायाः प्रचारायत
मध्ये मध्ये आशीर्वादं ददाति एव। अतएव महोदयानां कृते वारं वारं हृदयेन स्वागतं व्याहरामि। सत्रे अस्मिन् समागताः सन्ति अस्माकं प्रशिक्षण प्रमुखाः श्रीमन्तः धीरज मैठानी महाभागाः। एते महोदयाः योजनायाः सञ्चालने स्वकीयम् अमूल्यं क्षणं प्रदाय नानाविधरूपेण योगदानम् अथ च उत्साहवर्धनं कुर्वन्ति। येन एषा योजना सम्यक्तया अग्रे सरति। अतः महोदयानां कृते स्वागतम् अर्पयामि। ततः परम् अस्यां सभायां समुपस्थिताः अस्माकं समन्वयकाः श्रीमन्तः दिव्यरञ्जन महाभागाः, समन्वयिकाः सुश्री राधा शर्मा महोदयाः, अथ च अत्र उपस्थिताः सर्वे प्रशिक्षकाः। एतेभ्यः सर्वेभ्यः संस्कृत रक्षकेभ्यः स्व अभिनन्दनं समर्पयामि। यैः परिश्रमैः योजना एषा प्रतिपदं पुष्पिता पल्युता च भवति। कार्यालयतः साहाय्यं कुर्वन्तः श्रीमती पूनम मिश्रा महोदयाः, श्री ऋषभ महोदयाः, श्री शिवम गुप्त महाभागाः, श्री शांतनु मिश्र महाभागाः, एतेषां सर्वेषां कृते अहं स्वागतं ज्ञापयामि। अन्ततः कुशल संचालिकाभ्यः सुश्री आस्था महोदयाभ्यः, समुपस्थितेभ्यः शिक्षकेभ्यः, प्रशिक्षकेभ्यः, केंद्र प्रमुखेभ्यः येषां सहयोगेन योजना एषा प्रचलति, संस्थान पक्षतः अथ स्वपक्षतः स्वागतम् अभिनन्दनं च करोमि। वयं सर्वे सम्यक् रूपेण जानीमः यत् संस्कृतम् एका भाषा वर्तते। एषा भाषा वैज्ञानिकी भाषा अपि अस्ति, सर्वेषां भाषाणां जननी अपि अस्ति। एषा भाषा परिष्कृता परिशुद्धा च वर्तते। तावदेव न, संस्कृत शब्दस्य व्युत्पत्ति का अस्ति एतद् वयं जानीमः। यथा सम उपसर्ग भवति, क्रि धातु भवति, त प्रत्ययेन सुतागमेन सह संस्कृत शब्दस्य व्युत्पत्ति भवति। तो एतस्याः भाषायाः संवर्धनाय उत्तर प्रदेश संस्कृत संस्थानात् गृहे गृहे संस्कृतं योजना सञ्चाल्यमाना अस्ति। प्रदेशस्य मुख्यमंत्री महोदयस्य महत्वाकांक्षी योजना विद्यते, परन्तु अस्याः योजनायाः पृष्ठे चिन्तनं किम्, अस्याः योजनायाः उद्देश्यं किम्, किमर्थम् एषा योजना आनीता इति चिन्तनस्य विषयः। वस्तुतः मुख्यमंत्री महोदयस्य इच्छा वर्तते यत् प्रदेशस्य उत्तर प्रदेशस्य सर्वेषां विद्यालयानां बालाः संस्कृतम् अवश्यमेव वदेत्। एतस्य पृष्ठे अपि एकं चिन्तनं वर्तते यत् लघु लघु बालाः प्राथमिक विद्यालयेषु, आंगनवाड़ी केन्द्रेषु अथ च निजी विद्यालयेषु पठन्ति, तान् संस्कृतं प्रति रुचिः उत्पद्यते इति चिन्तनमस्ति। यदि संस्कृतं प्रति रुचिः भविष्यति तो माध्यमिक स्तरे, उच्चतर माध्यमिक स्तरे अथ च उच्च स्तरे संस्कृत विषयं स्वीकृत्य अध्ययनम् एते बालाः करिष्यन्ति। अन्ततो गत्वा एकस्य संस्कृत समाजस्य निर्माणं भविष्यति। तथा च चहुदिक्षु संस्कृत भाषायाः जय जयकारः भविष्यति। जेतु संस्कृतं जेतु भारतं गुञ्जायमाना भविष्यति। परञ्च गतचक्रस्य कक्षाणाम् अवलोकनं मया कृतं। बहुत्र दोषान्
मया दृष्टम्। एकः प्रशिक्षकः, तत्र अहं नाम न उच्चारयामि, तत्र प्रथमदिवसस्य पाठ्यक्रमः पाठयति स्म। सः, तत्र एकः बिन्दुः अस्ति, सः सा तत् प्रथमदिवसस्य पाठ्यक्रमे सः प्रशिक्षकः सम्यक् रूपेण उपस्थापनं न कृतवान्, येन किञ्चित् मया कष्टम् अनुभूतं, मनः अपि खिन्नः जातः। तो तेन प्रशिक्षकेन वाक्याभ्यासस्य अथवा पदाभ्यासस्य अपेक्षा तो व्यर्था भवति। केचन जनाः तत्र फलके विलिख्य पाठयन्ति, तत्रापि अशुद्धावर्तने दृश्यते। कुत्रचित् छात्राणाम् उपवेशनम् अपि सम्यक् नासीत्। एकः छात्रः देहल्यां तिष्ठति, एकः छात्रः दौलताबादे तिष्ठति। तत्र किञ्चित् अव्यवस्था परिलक्ष्यते। तर्हि यदा भवतां केन्द्रस्य कोऽपि शिक्षकः पाठयन् भवन्तं पश्यति, तो सः वदति, अरे यथा अहं पाठयामि तथैव एषः अपि पाठयति। तो भेदः कः? तस्मिन् समये अस्माकं आत्मविश्वासः किञ्चित् न्यूनः भवति, यस्य प्रभावः सर्वत्र दृश्यते। पाठनशैली दुर्बला भवति। वस्तुतः भवन्तः सर्वे प्रशिक्षकाः स्मार्ट प्रशिक्षकाः सन्ति। भवन्तः स्मार्ट कार्यं सम्पादयन्ति। एककस्य उपरि संस्थानेन बहुधनं व्ययीकृतं। 12 दिवसेषु प्रशिक्षणम् अहोरात्रम् अभवत्। तेन लाभः कः? अस्माकं वैशिष्ट्यं किम्? अस्माकं वर्णविषयः कः? चिन्तनस्य विषयः वर्तते एतत्। प्रशिक्षण प्रमुखेन धीरज महोदयेन वारं बोधितं यत् पाठ्यक्रमस्य प्रत्येकस्य बिन्दुपरि पाठयोजना निर्माय ततः कक्षायां प्रवेशः करणीयः। परन्तु अद्य पर्यन्तम् अपि तत् न अभवत्। यतोहि पाठ्ययोजना अस्माकम् उपक्रमः भवति, तदनुगुणम् एव वयं पाठयामः, तो किञ्चित् विशिष्टता दृश्यते। द्वितीयम् अस्ति पाठनवस्तूनि, पाठ्यवस्तूनि भवन्ति। तत्र किञ्चित् संस्कृतमयं वातावरणं निर्माति पाठ्यवस्तूनि। अतः पाठ्यवस्तूनि अपि आवश्यकानि। तत्र उत्पीठिका भवति, केन्द्रे उत्पीठिका भवति। उत्पीठिकायाम् उपरि तत्र लिङ्गानुगुणमपि तथा वयं यदि सज्जीकुर्मः तर्हि अस्माकं कक्षा विशिष्टा कक्षा दृश्यते। वामभागतः दक्षिणभागपर्यन्तं लिङ्गानुगुणम् एव वयं स्थापयामः। प्रप्रथमं पुल्लिङ्गं, पुनः आकारान्त स्त्रीलिङ्गम्, इकारान्त स्त्रीलिङ्गं, पुनः नपुंसकलिङ्गम्। एतेन क्रमेण एव वयं यदा स्थापयामः तर्हि अस्माकं कक्षा विशिष्टा कक्षा भविष्यति। तृतीयम् अस्ति कक्षायाः सज्जा। तत्र छात्राणाम् उपवेशनं सम्यक् भवेत्। लघुबालः अग्रे उपविशेत्, उन्नतः बालः पृष्ठे। एतेन क्रमेण यदा वयम् उपवेशयामः तर्हि अस्माकं कक्षा विशिष्टा कक्षा, स्मार्ट कक्षा, अस्माकं प्रशिक्षकाः स्मार्ट प्रशिक्षकाः एव दृश्यते। अन्तिमम् अस्ति पूर्वाभ्यासः। या पाठयोजना अस्माभिः निर्मिता तदनुगुणं गृहे एव अभ्यासं कृत्वा कक्षां वयं गच्छामः, तो भवतां संस्कृतकक्षा किञ्चित् विशिष्टं दृश्यते। ततः केन्द्रस्य अन्यः शिक्षकाः यदा दृक्षन्ति ते वदिष्यन्ति, ओहो वयं तो शिक्षकाः, परन्तु एते प्रशिक्षकाः सन्ति। प्रशिक्षकाः एव न, अपि तु एते ऐन्द्रजालकः अपि सन्ति। क्रीडित्वा ये संस्कृतभाषायां ज्ञानम् एते कारयन्ति। यतोहि भवन्तः संस्थान पक्षतः प्रशिक्षणं गृहीतवन्तः। यदि स्वेन दायित्वेन संस्थानं स्वस्य कार्यं निर्वोढवान्, तो अस्माकं दायित्वं 10 गुणं वर्धितम्। अतः अस्मिन् चक्रे आशासे एव न,
अपि तो पूर्ण रूपेण अहम विश्वस्मि यद भवन्तः 10 गुणम दायित्व बोधेन मनसि निधाय संस्कृतस्य वातावरणं निर्माय कार्यं करिष्यन्ति। अन्ते एतदेव उक्ता स्वकी वाणीं विरमामि। नमः संस्कृताय। जयतु भारतम, जयतु संस्कृतम। महोदयाय कोटिशः धन्यवादः। जानाति विविधाः भाषाः, जानाति विविधाः कलाः, आत्मानं स न जानाति यो न जानाति संस्कृतम्। अधुना अस्माकं मार्गदर्शनाय अहं संस्थानस्य प्रशासनिक अधिकारिणं श्रीमन्तं महेन्द्र कुमार पाठक महोदयं निवेदयामि। हरि ओम। हरिओम। शिवम महोदय, हाँ पाठ गुरुजी शिवम। जी अनिल जी, हेलो। हाँ कह रहे गुरुजी को पास मोबाइल रख दीजिए। हाँ ठीक है, कॉल पे है, अभी रख देते हैं, एक कॉल पे है। एक क्षण। हाँ जी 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 जी। आयुष्मान आशीर्वाद में क्षामी। हमको बोलना है। जी हाँ महोदय। चलिए, उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालित गृह गृह योजना में आप लोग सभी प्रशिक्षकों का, जो लोग ऑनलाइन माध्यम से जुड़े हुए हैं, उन सभी प्रशिक्षकों का बहुत हार्दिक अभिनंदन। आप लोग बहुत ही सुव्यवस्थित ढंग से प्रशिक्षण शिविर संचालित कर रहे हैं। इसके लिए आप लोगों का पहले बहुत बहुत धन्यवाद। यह योजना उत्तर प्रदेश संस्कृत संस्थान द्वारा चलाई जा रही है इस आशय से कि गृह गृह, इसका नाम ही है कि घर घर संस्कृत का प्रचार प्रसार हो और संस्कृत संस्थान से सारे घर के लोग, गांव गांव के लोग जुड़े। यही आशय है संस्कृत संस्थान का। इस आशय में आप सभी प्रशिक्षकगण बहुत ही अपना योगदान दे रहे हैं। इसके लिए बहुत बहुत धन्यवाद शासबाद संस्थान के तरफ से। अनिल गौतम जी इसके समन्वयक हैं, बहुत बढ़िया से इसका संचालन कर रहे हैं, देख रेख कर रहे हैं। जहां भी संस्थान के तरफ से सुधार की आवश्यकता हो वो लोग आप लोग सुझाव देंगे, संस्थान उस पर विचार करेगा और जहां भी कठिनाई आएगी संस्थान आपके साथ जुड़ा रहेगा, है और हमेशा रहेगा। दूसरी चीज ये है कि जो भी प्रशिक्षण शिविर में जो प्रशिक्षणार्थी आए उनको अच्छे तरह से आप लोग ज्ञान दें, अच्छे तरह से पढ़ाएं ताकि संस्कृत का लाभ उन लोगों को मिले। सबसे पहले प्रशिक्षण तो देना ही है लोगों को। देखिए, बिना लाभ का कोई चीज नहीं होता। कोई भी व्यापार आप लोग करेंगे तो व्यापार में सबसे पहले क्या देखेंगे ना कि भाई हमारा लाभ हो। तो आप संस्कृत पढ़ाइए तो पहले ये उन लोगों को जरूर बचाइए जो भी अभिभावक हैं या छोटे बच्चे हैं, उन लोगों के जेहन में ये डालना जरूरी है कि संस्कृत पढ़ने से, क्योंकि अभी तक ये अंधकार में है कि संस्कृत पढ़ करके क्या होगा, लोगों में ये विचार है। इस भ्रम को तोड़ना है
कि संस्कृत जो भी पढ़ेगा इसका बहुत उपयोग है। आप इस क्षेत्र में जा सकते हैं, आप इस क्षेत्र में जा सकते हैं, इसका उपयोग यहाँ कर सकते हैं, यहाँ कर सकते हैं। ज्ञान तो ज्ञान होता है, ज्ञान निर्मल गंगा जल के समान होता है, जहां भी ज्ञान जाता है उसको पवित्र कर देता है। तो ये प्रशिक्षणार्थियों के जेहन में डालना बहुत ही कार्य सिद्ध होगा, बहुत ही अच्छा रहेगा। इसलिए किसी तरह से ये दिमाग में डाला जाए कि संस्कृत पढ़ने से रोजगार सृजित होंगे। हमारे समझ से इस पर भी फोकस करना अनिवार्य होगा। अब इस योजना से लगे हुए श्री भगवान सिंह चौहान, शांतनु मिश्रा, हमारे संस्थान के सभी कर्मचारी, अधिकारीगण, सबको मैं धन्यवाद देता हूँ। इसी के साथ अपने वाणी को विराम देता हूँ। जयत भारतम, जयत संस्कृतम। कोटिशः धन्यवादाः महोदयाय। भवतः आशीर्वचनैः अभिप्रेरिताः वयम्। यथा चित्तं तथा वाचो, यथा वाचस्तथा क्रियाः, चित्ते वाचि क्रियायाञ्च साधूनाम् एकरूपता। अधुना अहं प्रशासनिक अधिकारिणं श्रीमन्तं जगदानंद झा महोदयं निवेदयामि यत् कृपया स्वकीयैः आशीर्वचनैः अस्माकं मार्गप्रशस्तं कुर्वन्तु इति। शिवम महोदय जरा जी बताइए। झा गुरु जी को जरा सूचित कर दीजिए, मोबाइल रख दीजिए उनके सामने। अस्तु, नमांसि सर्वेभ्यः। अद्य गृहे गृहे संस्कृतम् इत्यस्याः योजनायाः उद्घाटनं भवति। अस्मिन् अवसरे अहं सर्वान् आशीर्वादान् प्रयच्छामि। गृहे गृहे संस्कृतम् एषा योजना चिरप्राचीना उत्तर प्रदेश संस्कृत संस्थानस्य, परन्तु चिरपुरातनी अपि एषा योजना चिरनवीना भवति, संजायते। प्रतिमासम् अस्याः योजनायाः समुद्घाटनं भवति। अनेन एषा योजना प्रतिवर्षं चिरनवीना संजायते। अस्मिन् अवसरे ये अत्र प्रशिक्षणार्थिनः सन्ति, ये प्रशिक्षणं प्रदास्यन्ति, तेभ्यः सर्वेभ्यः धन्यवादं वितनोमि। पाठयेम संस्कृतं जगति सर्वमानवान् इति धिया वयं सर्वे सर्वमानवान् लक्ष्यीकृत्य संस्कृतं पाठयेम इत्येव उक्त्वा विरामि वाक्। सर्वेभ्यो नमो नमः। कोटिशः धन्यवादः महोदयः। प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्नविहता विरमन्ति मध्याः, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, प्रारब्धमुत्तमजनान् परित्यजन्ति, प्रारब्धमुत्तमजनान् परित्यजन्ति। येषां भाषणेषु वाक्येषु च एतादृशीं प्रेरणाम् एव सर्वदैव भवति, तादृशम् अस्माकं कुशल प्रशिक्षण समन्वयकं श्रीमन्तं धीरज मैथाणी महोदयम् अहं विषयोपस्थापनाय निवेदयामि। धीरज महोदय।
धीरज महोदय अस्ति वा? हरि ओम्। आम्। ओम रत्नाकरा धौतपदा हिमालय किरीटिनी ब्रह्मराजस्य रत्नाढ्यां वंदे संस्कृत मातरम वंदे भारत मातरम। ओम अद्यतन अस्मिन् समुद्घाटन सत्रे समुपस्थिता अस्माकं संस्थानस्य पदाधिकारिषु समस्त सांस्कृतिक कार्यक्रमाणां संवाहकाः सर्वेक्षकाः श्रीमन्त महेन्द्र कुमार पाठक महोदयाः अथ च संस्कृत प्रतिभान्वेषणे सततं तत्पराः वरिष्ठ तत्पराः प्रशासनिकाः श्रीमन्तो जगदानंद झा वर्याः अस्माकम् अस्याः योजनायाः योजना प्रभारिणः प्रधान सहायकः श्रीमन्त भगवान सिंह चौहान महोदयः योजनायाः अस्याः समन्वयकः श्रीमन् अनिल गौतम महोदय सहयोगिनो श्रीमन् दिव्यरंजन सुश्री राधा शर्मा महोदये च। बालेषु संस्कृतं प्रति रुच्युत्पादिका गृहे गृहे संस्कृतम् इत्येषा योजना इत्यस्याः योजनायाः ये इत्येतां योजनां ये तत्र केन्द्रं केन्द्रं विद्यालयं विद्यालयं गत्वा साकारीकुर्वन्ति तादृशाः संस्कृतसंवाहकाः आत्मीयाः शिक्षकाः सत्रस्य संचालिका अत्यन्तम् आस्थया कुर्वती सुश्री आशा शुक्ल महोदय अथ च सर्वेपि केन्द्राध्यक्षाः अत्र समुपस्थिताः सर्वेपि संस्कृतप्रेमिणः भ्रातरो भगिन्यश्च। यथा अनिल महोदयेन उक्तं बालेषु संस्कृतं प्रति रुच्युत्पादिका गृहे गृहे संस्कृतम् इति योजना सदृश्यासे यथा शीर्षकं विद्यते संस्कृतेन बौद्धिक विकासः। संस्कृत नाम संस्कृत भाषया अस्माकं बुद्धेः विकासः। तो बालेषु यदा संस्कृतं प्रति रुच्युत्पादनं सम्पत्स्यते तदनुसारं ते प्राथमिक स्तरे रुचि समुत्पन्ना चेत् माध्यमिक स्तरे संस्कृतं पठिष्यन्ति पुनः उच्च स्तरे च संस्कृतम् अध्येष्यन्ति। तो एवं क्रमेण तेषां तत्र क्रमिक विकासः सम्भविष्यति। एतस्मिन्नेव क्रमे स्वीये आशीर्वादे अस्माकं सर्वेक्षकाः महेन्द्र कुमार पाठक महोदयाः तत्र भणितवन्तः प्रशिक्षार्थिनां तत्र प्रशिक्षार्थिषु अस्माभिः ध्यानं देयं यत् संस्कृतपठनस्य के लाभाः। तदर्थमेव एतत् अद्यतनं सत्रं समुद्घाटनमिति तत्र संस्कृतेन बुद्धेः बौद्धिक विकासः इति शीर्षकमादाय समायोजितं विद्यते। नूनमेव प्रयोजनमनुद्देश्य न मदपि प्रवर्तते। प्रयोजनेन विना मूर्खोऽपि तत्र कार्ये संलग्नः न भवति। तो अस्माकं सर्वेक्षक महोदय यथा उक्तवान् यद् लाभः अस्माभिः नूनमेव वक्तव्याः एतस्य मार्केटिङ्ग् अपेक्षितं तेनैव अन्ये तत्र प्रवृत्ताः भविष्यन्ति। यद्यपि बहुविधानि प्रशिक्षणानि समाजे प्रचलन्ति कियन्ति तानि सार्थकानि इत्यस्य यद् मापकमस्ति तदस्ति यावन्तः तदीयं लाभं जानन्ति तावन्तः एव तस्य तत्र
साकाररूपं तस्य उद्देश्यानुगुणं प्रयोजनं तत्र सिद्ध्यति। तो एतस्मिन्नेव क्रमे अस्माकं प्रशासनिक अधिकारिणः आभाषिकपटलेन संस्कृतप्रचारे विचक्षणाः सर्वदा अपि अस्मान् आनन्दयन्ति तादृशः जगदानन्दमहोदयः उक्तवन्तः, इयं योजना चिरप्राचीना सती अपि चिरनवीना। यतः अनया योजनया एव उत्तरप्रदेशे संस्कृतस्य विकासेन सह उत्तरप्रदेशस्य सर्वेषामपि शिक्षार्थिनां सर्वेषामपि शिक्षकाणाम् अनया योजनया सम्बद्धानां सर्वेषामपि संस्कृतेन बौद्धिकविकासः तु जायमानः अस्ति, अपि तु संस्कृतेन सांस्कृतिकः विकासः, भाषागतविकासः एवं सर्वविधविकासः तत्र जायमानाः सन्ति। तदीयम् एकं तत्र कारणम्, इयं योजना चिरप्राचीना सती अपि चिरनवीना विद्यते इति एतद् वाक्यं तत्र उपस्थाप्य अस्मान् सर्वान् अपि अभिषिक्तवान् अस्ति अस्माकं प्रशासनिक अधिकारी। तो अधुना अत्र यद्यद् सर्वैरपि समुपस्थितैः विद्वद्भिः प्रतिपादितं तदेव समादृत्य तदेव आधारीकृत्य किञ्चित् अहमपि वक्तुम् उपक्रमे। यद् मानवजीवनस्य प्रगत्यै बौद्धिकविकासः अपरिहार्यः। मानवजीवनं यदस्ति, यद् मानवीयजीवने वैषम्यमस्ति, दिवारात्रिः पुनः सुखं स्यान्तरं दुःखं, दुःखस्यान्तरं सुखम्, एतद् विद्यात् समासेन लक्षणं सुखदुःखयोः। कदापि जीवने प्रातिकूल्यं भवति, कदाचित् आनुकूल्यं, कदाचित् दुःखं, कदाचित् सुखं, क्वचित् उष्णं, क्वचित् शीतलं। तो एवं विधं यद् अस्माकं मानवीयं जीवनमस्ति, तदीयमानवीयजीवनस्य प्रगतिः बौद्धिकविकासः नूनमेव अपेक्षितः। तो बौद्धिकविकासस्य बहूनि कारकाणि भवन्ति। तो तानि कारकाणि यदा वयं पश्यामश्चेत् तत्र बौद्धिकविकासस्य बुद्धिः एव तत्र विवेकस्य तर्कस्य निर्णयशक्तेश्च आधारः। तस्मात् बौद्धिकविकासे ये कारकाः सन्ति तेषां मध्ये संस्कृतभाषायाः विशिष्टं किञ्चन योगदानं विद्यते। आनुवंशिकतायाः आधारे अपि संस्कृतं संस्काररूपेण कार्यं करोति। बालकः यदा संस्कृतश्लोकानां श्रवणं करोति बाल्ये, तदा तस्य स्मरणशक्तिः तीव्रा भवति, मनश्च अनुशासितं भवति। पर्यावरणे अपि संस्कृतं तत्र शुद्धतां पवित्रतां जनयति। यत्र संस्कृतमन्त्रः संस्कृतसूक्तया संस्कृतसुभाषितानि च उच्चार्यन्ते तत्र सकारात्मकं वातावरणं निर्मितं भवति। किम् एतद् यद् वदामि तद् अस्माकं शिक्षके अनुभूतं वा? वदन्तु एकवारं। संस्कृतमन्त्राणां, संस्कृतश्लोकानां, संस्कृतवाक्य द्वारा जनितं वातावरणं निर्मितं भवति इत्येतत् अध्याये द्वितीयं ग्रन्थः विद्यते। तो तत्र सूत्रात्मक पद्धत्या अभ्यासेन छात्राः क्रमबद्धं चिन्तनं, तार्किकशक्तिं विश्लेषण कौशलं च अधिगच्छन्ति। तो भाषायाः विकासे संस्कृतं परमोपकारकम्
एषा भाषा ध्वन्यात्मक दृष्टा शुद्धा, व्याकरण दृष्टा सुव्यवस्थिता, संस्कृताध्ययनं श्रवणं भाषणं पठनं लेखनं चतुर्विधानि कौशलानि पूर्णतया विकसितानि भवन्ति। तर्कशक्तौ तत्र संस्कृतस्य योगदानं सविशेषं। न्यायशास्त्रं, मीमांसाशास्त्रं, विद्यार्थिवाद, तर्ककौशलं ददाति। सूत्रवाक्यानि ध्वनि आगच्छति वा? आं महोदय। मध्ये अहमेकं प्रश्नं पृष्टवान्, तस्य उत्तरं नागतम्। अतः अहं चिन्तितवान् काचित् बाधा श्रेयांसि बहुविघ्नानि यदि वाक्यमत्र चरितार्थं जातं। तो यदा वयम् एतद् अवलोकयामः तो तदा यानि कारकाणि सन्ति बौद्धिकविकासस्य नाम बुद्धिर्विकासस्य तानि कारकाणि संस्कृतेन प्रत्यक्षतया परोक्षतया वा तत्र सार्थकानि भवन्ति। तो मानवजीवनस्य प्रगत्यै बौद्धिकविकासः परमावश्यकः। संस्कृतं न तु केवलं प्राचीनसंवादस्य साधनम्, अपि तु बुद्धेः शक्तेः संवर्धनाय एकं शक्तिशाली साधनं, यत्र व्याकरणं तार्किकशक्तिं च वर्धयति, साहित्यं विचारगौरवं जनयति, भाषाशिक्षणं चतुर्विधानि कौशलानि विकसितानि करोति, तर्कशास्त्रं विश्लेषणशक्तिं दृढयति। तो एवं संस्कृतस्य अध्ययनं न केवलम् आध्यात्मिक दार्शनिक दृष्ट्या अपि तु आधुनिक व्याकरण विज्ञान दृष्ट्या अपि अत्यन्तं प्रासङ्गिकम्। इत्येतदेव समादृत्य अस्माकं मुख्यमन्त्री महोदयस्य प्रप्रथमं निर्देशयत् उत्तरप्रदेशस्य येन केनापि माध्यमेन सञ्चालनेन प्रत्येकस्य विद्यालयस्य यः कोऽपि छात्रः स भवेत् स नूनमेव संस्कृतेन वदन् दृश्येत। तो तत्र इयं दूरदर्शिता मुख्यमंत्री महोदयानां तत्र विद्यते। तो सूत्रात्मक व्यवस्था संगणक विज्ञाने कृत्रिम बुद्धौ च अत्यन्तम् उपयोगी संस्कृत शिक्षणम्। अतः इदम् अस्माकं भाषा अस्माकं तत्र संस्कृतये चिन्तनाय व्यक्तित्व विकासाय च कश्चन अमोघम् अस्त्रम्, अमोघं साधनम्, अमोघं माध्यमं च भवितुमर्हति। तो एवं यदि वयं यानि अत्र कारकाणि उपस्थापितानि तेषां तानि कारकाणि यदि वयं पश्यामश्चेत् विद्या ददाति विनयं विनयाद् याति पात्रताम् इति यदस्ति, विद्या एव मानवे विनयं ददाति। विनयी व्यक्ति सर्वदा कूल माइंड भवति। कूल माइंड जना एव तत्र एतद्यत् कारकमस्ति तदेव बौद्धिकविकासस्य मूलम्। यदि जनः व्यग्रः अस्ति तो व्यग्रचित्त हतो जपः। यत् चिन्तितमस्ति यत् सङ्गृहीतमस्ति बुद्धौ, यदि तत्र व्यग्रता अस्ति व्यवहारे वदने कार्यकरणे चेत् तत्र पुनः तत्र यदि स वक्तृरूपेण स्थिते तदीयं वाक्यं, कार्यकर्तृ तदीयं कार्यम् अभिव्यग्रतां प्राप्नोति। अतः विद्या ददाति विनयम् इत्येतद् यत् कारकमस्ति तत् एकं कारकं बुद्धेः बौद्धिकविकासस्य संस्कृतेन सम्बद्धं भवितुमर्हति। संस्कृतस्य व्याकरणिकं तन्त्रं पश्यामश्चेत् विश्वस्य अद्वितीयं, विश्वस्य न संसारस्य अद्वितीयम्। पाणिनिना रचिते अष्टाध्यायी ग्रन्थे लघुसूत्रैः सारगर्भिताः तत्र सारगर्भितार्थाः तत्र प्रतिपादिताः। यत्र अल्पाक्षरमसन्दिग्धं सारवद् विश्वतो मुखम् हस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदु। एवं सूत्र पद्धति छात्रेषु तार्किक चिन्तनस्य विश्लेषण शक्तिं क्रमबद्धतां च जागरयति। तो संस्कृत व्याकरणस्य अभ्यासं मस्तिष्कस्य अनुशासनम्। बहवः व्याकरणं पठितुम् अत्यन्तं काठिन्यम् अनुभवन्ति। तस्य मूलं यद् बुद्धिः अनुशासिता नास्ति,
बुद्धौ काचिन न्यूनता अस्ति एतन्न अनुशासिता बुद्धि। यदि अनुशासितं जीवनमस्ति चेत् अत्यन्तं व्यवस्थितम्, अनुशासितं वाक्यमस्ति चेत् तत् सार्थकम्। यदि वयं बुद्धिम् अनुशासितां कर्तुं प्रयतामहे तदा वयं सहजतया व्याकरणं रचितुं, व्याकरणम् अध्येतुं, व्याकरणं समधिगन्तुं शक्नुमः। एतद् अभवत् व्याकरणम्। इदानीं साहित्यिकदृष्ट्या पश्यामः चेत् संस्कृतसाहित्यं मानवचिन्तनस्य अत्यन्तसागरः। कालिदासं पठन्तु, भवभूतिं पठन्तु, बहवः तत्र संस्कृतकवयः तेषां चिन्तनं पश्यतु। यं यं व्यतीयाय पतिं वरांसं विवर्ण भावः स भूमिवाला। यं सा चंद्रमुखीम् अपश्यत् स एव तस्य मुखमेव। तो वेदाः, उपनिषदः, महावाक्यकाव्यानि, नाटकानि, नाट्यानि, नीतिग्रन्थाः एतेषु मानवजीवनस्य पक्षाः विवेचिताः सन्ति। तान् वयं यदा पठामः चेत् तन्नूनमेव अस्माकं बौद्धिकविकासः एकं तत्र सांस्कृतिकविकासः, सामाजिकविकासः अपि सम्भविष्यति। उपनिषद्वाक्यं पश्यामः, सत्यं ज्ञानम् अनन्तं ब्रह्म। गीता च मनुष्यस्य कर्तव्यं स्पष्टीकरोति, यत् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। तो एवं साहित्येन न केवलं भावनाः परिष्कृता भवन्ति, अपितु विवेकः, विचारगौरवं, बौद्धिकपरिपक्वता च वर्धते। यतः तत्र इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः। यदि अनुशासितं जीवनं चेत् इन्द्रियाणि अपि अनुशासितानि भविष्यन्ति, निगृहीतानि भविष्यन्ति। यथा इन्द्रियाणि तथैव मनः अपि भवति। तो मनः यदि संयमितं चेत् मनसस्तु परा बुद्धिः, तदा बौद्धिक विकासः सम्भविष्यति। भाषाकौशलं विकासदृष्ट्या वयं पश्यामः चेत् संस्कृतशिक्षणेन छात्राणां श्रवणं, भवन्तः यदा कक्षायां पाठयन्ति चेत् किं लेखितुं निर्दिशन्ति वा? प्रायेण शिक्षकः, अन्य भाषाया शिक्षकः बच्चों हम बहुत अच्छी बात बता रहे हैं, चलो चलो पेन निकालो, कॉपी निकालो, जल्दी नोट करो। तो यदा एवं भवति तदा पुस्तकस्य या विद्या परहस्तगतं धनं प्राय कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुनः अग्रिमदिने स एव शिक्षकः पृच्छति, किम् एतद् स्मृत्वा आनीतं वा? कल हमने क्या पढ़ाया था? सर हमारी कॉपी तो घर में रह गई। पश्यतु, यदि सा संस्कृत अस्माकं यदि भाषाकौशलानि यानि सन्ति, श्रवणम् इत्यादीनि, श्रवणं, भाषणं, पठनं, लेखनं, अनेनैव वैज्ञानिकक्रमेण यदि सा आगमिष्यत् चेत् तदा पुनः अग्रिमदिने एतद् वाक्यं स न अश्रोषत्। तो एवं प्रकारेण पुनर्वदामि, संस्कृतशिक्षणेन छात्राणां श्रवणं, भाषणं, पठनं, लेखनम् इत्यादीनि चतुर्विधानि कौशलानि सम्यक्तया विकसितानि भवन्ति। यदि एतानि एव सम्यक्तया विकसितानि चेत् तत्र कुत्र अवशिष्टः बौद्धिकविकासः? तो एवं काव्येष्वपि उक्तं, शब्दशक्ति परां देवीं वाणीं सम्प्रददाति या संस्कृतेन संस्कृतां बुद्धिं पूतां करोति नः अस्माकं सर्वेषामपि शब्दशक्तिः वाणीं देवीं सम्प्रददाति, संस्कृतेन संस्कृता इयं वाणी बुद्धिं पूतां करोति अस्माकं। तो एतत् सर्वमपि अस्ति। पुनः अनेन सहैव तर्कशक्तिविश्लेषणं, संस्कृतशास्त्रेषु विशेषतया न्यायशास्त्रं महत्वपूर्णम्। तत्र प्रत्येकं सूत्रं गूढार्थयुक्तं। युक्त्या विनेव शास्त्राणि न स्पृशन्ति मनोबुधाः। युक्त्या विना शास्त्राणि मनः न स्पृशन्ति। तो युक्ता ही सर्वं न्यायते, युक्ति प्राणो ही मेधसः। युक्ति ही प्राणो ही मेधसः, मेधा बुद्धि तस्य प्राणः युक्ति। तो युक्त्या बिना शास्त्राणि न स्पृशन्ति।
यदि युक्ति ही नास्ति चेत शास्त्राणां स्पर्श शास्त्राणां चिंतनं शास्त्राणां पठनं न संभवति। अतः सूत्र विश्लेषणेन छात्रः प्रश्नं पृच्छति, उत्तरं च विचिन्वयति, तर्कं च करोति, तो एवं बौद्धिक शक्तेः गहनं रूपं प्राप्नोति। आधुनिक परिप्रेक्ष्ये यदा वयं पश्यामः चेत् अद्यतनकाले अपि संस्कृतस्य प्रासंगिकता अत्यन्तं विद्यते। कमपि उत्तरं दातुं यः समर्थः सः कंप्यूटरः। कम अपि उत्तरं कंप्यूटरं संगणकं। तो कंप्यूटर विज्ञानस्य कृत्रिम बुद्धेः निर्माणे सूत्रात्मक व्यवस्था अत्यन्तम् उपयोगिनी भवति। नवीनं नूतनं ज्ञानं संस्कृतेनैव लभ्यते, पुरातनं यत् तत्र भवद्गद्यापि शोभनं। जगदानंद महोदयेन यथा भणितमासीत्, चिरनवीना सति अपि चिरपुरातनी सति अपि चिरनवीना, पुरापि नवम् इति पुराणम्। तो एतदेव प्रतिपादयति, नवीनं नूतनं ज्ञानं संस्कृतेनैव लभ्यते। संस्कृते रचितानि शास्त्राणि अत्यन्तं पुरातनानि, परन्तु प्रासंगिकता अद्यापि विद्यते। 2025 मध्ये पुनः अग्रेपि वर्तिष्यते। एवं यदि सर्वमपि अतः संस्कृतं केवलं प्राचीनं न अपितु भविष्योन्मुखं विज्ञानं विद्यते। अतः अस्माकं ये शिक्षकाः सन्ति, ये अस्माकं केन्द्राध्यक्षाः सन्ति, शिक्षार्थिनः सन्ति, अत्यन्तं गौरवेण संस्कृतं पठन्तु। भगवता सह अस्माकं योजना प्रभारिणा सह न, भगवता भगवान् यस्य इयं सृष्टि, तेन सह यदि वार्ता करणीया चेत् संस्कृतमाध्यमः अपेक्षितः। यदा मरणासन्नावस्थां वयं प्राप्स्यामः तदा संस्कृतेन यदि वदिष्यामः चेत् इयं देववाणी, यमस्य दूताः देववाणीं श्रुत्वा अवगमिष्यन्ति, अयं तु देवलोकस्य जनः, नरकलोके न नेतव्यः। तो तस्मात् तत्र एतद्वां तत्र परिहासेन उक्तवान्, यदि एतत् सर्वं यद् अस्माभिः अस्मिन् सत्रे चर्चितं तत् उपसंहर्तुं यदि वयं प्रयतामहे चेत् अन्ततः एतदेव लभ्यते यत् संस्कृतव्याकरणेन तर्कशक्तिः वर्धते, साहित्येन विवेकः, विचारगौरवः, परिपक्वता च प्राप्यते। भाषा शिक्षणेन संपूर्ण कौशल विकासः संभवति। तर्कशास्त्रेण विश्लेषणात्मक शक्ति प्रबला भवति। विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं यदस्ति। तो एवं संस्कृतं न केवलं भारतस्य गौरवम् अपितु संपूर्ण मानव जातेः बौद्धिक विकासाय मार्गदर्शनम्। अतः सर्वेपि छात्राः अध्यापकाः श्रद्धया संस्कृताध्ययनं कुर्वन्तु। एषा भाषा अस्माकं बुद्धिं, जीवनं, व्यक्तित्वं च समुज्ज्वलिष्यति। यदि नूनमेव कन्फर्म् अस्ति, निश्चितम् अस्ति नूनमेव, तो एकम् अहं वक्तुम् इच्छामि। अस्माकं शिक्षकाः, अस्माकं शिक्षार्थिनः, अस्माकं समन्वयकः, अस्माकं पदाधिकारिणः, यदि भाषायाः विषये तु वयं वदामः, यदि अहं संस्कृतम् अवगच्छामि, संस्कृतं वदामि, संस्कृतं पठामि, एतस्य प्रयोजनं केवलम् एवमेव नास्ति, संस्कृतेन व्यवहारः भवेत्। अधुना बौद्धिकविकासे तत्र यानि कारकाणि सन्ति, उपकरणानि, तानि यानि अत्र उक्तानि, संस्कृतव्याकरणेन तर्कशक्ति, संस्कृतसाहित्येन विवेकः, विचारगौरवं, परिपक्वता, भाषाशिक्षणेन सम्पूर्ण कौशलविकासः, अग्रे तत्र तर्कशास्त्रेण विश्लेषणात्मक शक्तिः, एता याः प्राप्तयः सन्ति, तो तानि तत्र कदा भविष्यन्ति? तदा भविष्यन्ति यदा वयं संस्कृतशास्त्राणाम् अध्ययनं करिष्यामः।
संस्कृतभाषाशिक्षणस्य मुख्यमन्त्रीमहोदयस्य प्रयोजनं केवलम् एतद् नास्ति यत् उत्तरप्रदेशस्य सर्वोऽपि छात्रः संस्कृतेन वदेत्। मुख्यमंत्री महोदय तां दूरदर्शितां जानाति यत् संस्कृतम् अधीत्य छात्रः संस्कृतस्य शास्त्राणि पठिष्यति, पुनः पठित्वा व्याकरणेन तर्कशक्तिं वर्धिष्यते, पुनः साहित्येन विवेक विचार गौरव परिपक्वतां च लप्स्यते, भाषा शिक्षणेन संपूर्ण कौशल विकासं करिष्यति, पुनः तर्कशास्त्रेण विश्लेषणात्मक शक्तिं प्रबलीकरिष्यति। इत्येतानि उद्देशानि अस्माकं मुख्यमन्त्रिणां तत्र स्युः। तो अद्य अस्माभिः एतद् अत्र अस्मिन् सदरे चर्चितम्। एतस्य चर्चितस्य प्रयोजनं किम्? यदा एतत् सर्वमपि अस्माकं व्यवहारे भविष्यति, यदा एतत् सर्वं व्यवहारे न भविष्यति चेत् प्रमादेन हतं श्रुतं, प्रमादेन श्रुतं तत्र हतं भवति, मारितं भवति। तो इत्येतदेव अहम् अद्य अत्र भवतां समक्षम् उपस्थाप्य अस्माकम् अस्मिन् सत्रे आशीर्वादेन अस्मान् सिक्तवद्भ्यां महेंद्र पाठक महोदय, जगदानंद झा इत्येताभ्यां महोदयाभ्यां सविनयं धन्यवादं वितीर्य सर्वेषाम् अपि अत्र उपस्थितानाम् उत्साहं वर्धयन् तावदहं विरमामि। अहं वक्ता नास्मि, भवन्तः यद्वदन्ति तदेव किञ्चित् सहायक सामग्री रूपेण स्वीकृत्य यथा यथा देवी माता संस्कृतं यथा यथा प्रेरयति तथा तथा तत्र अस्याः वाण्या निस्सरति इत्येतदेव अहं तावत् इत्येतां भावनां भावयित्वा भवद्भ्यः सर्वेभ्योऽपि अस्य सत्रस्य समायोजकेभ्यः धन्यताम् उक्त्वा जयतु संस्कृतं जयतु भारतम् इति उद्घोष्य संस्थानमेतत् जयतु भुवि उत्तरप्रदेशजमद्भुतम् इति भगवन्तं सम्प्रार्थ्य अत्रैव अवसाययामि। नमो नमः, सादरं सर्वेभ्योऽपि धन्यवादः। हार्दिक्यः धन्यवादः महोदयः। भवतः आशीर्वचनैः अभिप्रेरिताः वयम्। धन्या भारत भूरेषा, धन्यास्माकं परम्परा। असम्प्रति समागतेभ्यः सर्वेभ्यः धन्यताम् आविष्कर्तुम् अहं संस्थानस्य कुशल प्रशिक्षण समन्वयकं श्रीमन्तं दिव्यरञ्जन महोदयं निवेदयामि। वंदे संस्कृतमातरम्। अत्र भगवतः कृपाप्रसादेन मातुः सरस्वतीदेव्याः कृपया भवतां समेषां च सहयोगेन गृहे गृहे संस्कृतम् इति योजनायाः उद्घाटनसत्रम् अत्र प्रायः सम्पन्नं। तत्र सर्वादौ अहम् अस्माकं ये संस्थानस्य प्रमुखसचिवाः वर्तन्ते श्रीमन्तः आलोक कुमार वर्याः, अथ च अस्मन्मान्याः निर्देशकाः येषां निर्देशने एषा योजना प्रचलति, तादृशाः अस्माकं विनय श्रीवास्तववर्याः, वरिष्ठ प्रशासनिक अधिकारिणः डॉक्टर दिनेश मिश्र वर्याः, प्रशासनिक अधिकारिणः डॉक्टर जगदानंद झा वर्याः, योजना प्रमुखाः श्रीमन्तः भगवान सिंह चौहान वर्याः, अस्माकं प्रशिक्षण प्रमुखाः सुधीष्ट कुमार मिश्र वर्याः, सर्वेक्षकाः महेंद्र पाठक वर्याः, अथ च अस्याः योजनायाः मुख्य समन्वयकाः डॉक्टर अनिल कुमार गौतम वर्याः, समेपि
समन्वयकाः प्रशिक्षणसमन्वयकाः धीरज मेठाणीवर्याः राधा शर्मावर्या अथ च ये निरन्तरं प्रयत्नशीलाः वर्तन्ते अस्माकं समेऽपि श्रद्धेयाः प्रशिक्षवः समेऽपि प्रेयांशः छात्राः समेऽपि तत्र यत्रापि इयं कक्षा प्रचलिष्यति एताः कक्षाः प्रचलिष्यन्ति तत्रत्य प्रशिक्षकाः केन्द्राध्यक्षाः आचार्याः अस्मिन् सत्रे सञ्चालनं कृतवती आस्था शुक्ला महोदया मंगलाचरणं मुकेश कुमार पाठक वर्याः तत्र खुशी शर्मा वर्या सरस्वती वंदना विहितवती संस्थान गीतिकां सोनू देवी विहितवती स्वागत गीतिकां प्राञ्जल विहितवती एतेभ्यः सर्वेभ्यः अपि अहम् एकस्वरेण अस्य सत्रस्य सफलतायै कुशल संचालनाय च उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं धन्यवादान् वणामि। पुनरेकवारं सर्वेभ्यः शुभकामनाः प्रयच्छन् धन्यवादं च व्याहरन् स्वां गिरां विरमामि। समेषां प्रति धन्यवादं उक्तवन्तः महोदयायै मम पक्षतः कोटिशः धन्यवादः। सम्प्रति सत्रमिदं सम्पूर्तिं याति। भवन्तः अत्र समागत्य सहभागं कृतवन्तः अतः भवतां सर्वेषां कृते कोटिशः धन्यवादाः। अधुना शान्तिमन्त्राय अहम् इना दुबे महोदयां निवेदयामि। सर्वेभ्यः नमो नमः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा छल छल कल कल प्रहवतु दिशि दिशि पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। सर्वेभ्यः नमो नमः। अस्तु, भवतां सर्वेषां कृते कक्षा सञ्चालनाय कोटिशः शुभकामनाः। नमस्कारः। अत्र अस्य सत्रस्य तकनीकी नियन्त्रकः सत्यं मिश्र महोदय अपि धन्यवादार्हः। तो महोदयस्य कृते अपि एकं कार्यम् अत्र उक्तमासीत्। पुनः सत्यं मिश्र महोदय यदि समग्रं सत्रं श्रुत्वा यदपि किमपि तत्र वक्तुं यदि इच्छति चेत् अहम् आकारयामि। सत्यं मिश्र महोदय। हरि ओम।